ओम यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरी तस्मै ब्रह्मज ब्रह्मा च आयुः कीर्तिं प्रजां ददुः भागधेयेनैवैनं प्रणयति ब्राह्मण आर्षेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविदिद्ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्या नाश्लीलङ्गे एप्तयेदेता एव देवताः प्रीणाति पर्याप्या अनन्तराजाय सर्वस्तोमोति रात्रमुत्तममहर्भवति सर्वस्याप्यै सर्वस्य युक्ये सर्वमेव तेनाप्नोति सर्वं जगति आनन्दो ब्रह्मेति व्यजानात् आनन्दाध्येव कल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिशंविशन्तीति श्रीशा भार्गवीवारुणी विद्या परमे व्यामन् प्रतिष्ठिता एवं वेद प्रतिष्ठति अन्नपानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या वनमालीगदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु तत्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः तोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे बोधकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः मयि विजगतां सर्वदां राज्यलक्ष्मीः शतमानं भवति सदायुः पुरुषस्य तेन्द्रिया आयुष्येवेन्द्रिये प्रतितिष्ठति श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।